भगवन् देवदेवश रहस्यं वटुकाय मे ब्रूहि येन वशीकुर्यात् साधको भैरवं शिवम् शृणुदेवि परं गोप्यं कथयामि सुशोभने रहस्यं सिद्धिदं साक्षात् बटुकस्य महात्मनः सर्वे बटुकदेवस्य साधने ये निरूपिताः उपाया निष्फला एव विधानं वीरसाधनं यो वीरसाधनं हित्वा उपायं चान्यमाश्रयेत् न स सिद्धिं वाप्नोति नरो वर्षशतैरपि दक्षिणे भूचरः पातु वामे पातु सदा शिवः केशान् पातु विशालाक्षो मूर्धानं मे मरुत्प्रियः मस्तकं पातु भृगुवीशो नेत्रं पातु महामनाः कपोलौ पातु वीरेशो गण्डौ गण्डारिमर्दन उत्तरोष्ठं विरूपाक्षो यधरे योगिनी प्रियः दन्ते वक्षसि विद्वंसि चिबुके पातु कालधृक्